ॐ श्री गणेशाय नमः। अथ श्री महाविष्णु स्तोत्रम्। सूत उवाच। ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितम्। स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वजा। दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्य जगत् उत्पत्ति कारण मत्स्यावतार वेदानाम् उद्धाराधार रूपका। सत्यव्रतधराधीश मत्स्यरूपाय ते नमः। जयाकूपार दैत्यारे सूर्यकार्य समर्पका। अमृताप्तिकरेशान कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धार कृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वैर्दृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितम् बलिं संच्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुका गर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटेयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महिं योषा वुञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारी जलात्मसु। रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीठवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः। उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा। भवतां नाशयिष्यामि दुःखं परमदुःसहम्। वृणध्वं च वरं मत्तो देवाः परमदुर्लभम्।
ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रम् कलय उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा। अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः। नोपसर्गा न बेताला न ग्रहा ब्रह्म राक्षसाः। न रोगा वातिकापैताः श्लेष्म संभविनस्तथा। नाकालमरणं तस्य कदापि च भविष्यति। शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः। किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः। देवा भवेत्सु यद्दुःखं कथ्यतां तत्संशयम्। नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वजा। दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्य जगत् उत्पत्ति कारण मत्स्यावतार वेदानाम् उद्धाराधार रूपका। सत्यव्रतधराधीश मत्स्यरूपाय ते नमः। जयाकूपार दैत्यारे सूर्यकार्य समर्पका। अमृताप्तिकरेशान कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्योद्धार कृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वैर्दृप्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं संच्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः।
म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षवाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवाः परमदुर्लभम् ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः नोपसर्गान् बेताला न ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्तिः न दूरतः देवा भवेत्सु यद्दुःखं कथ्यतां तत्संशयम् नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वजा दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतार वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्योद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा
महादैत्यं ददारयः करजैर्विदृक्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं संच्छलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षवाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसाः न रोगा वातिकापैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवेत्सु यद्दुःखं कथ्यतां तत्संशयम् नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् सूत उवाच
ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितां स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वजा दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतार वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे शूर्यकार्यसमर्पका अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वैर्दृक्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं संच्छलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यो देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षवाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः।
मयि भक्तिं परां कृत्वा न तं शोकः स्पृहेत् कदा। अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः। नोपसर्गान् बेताला न ग्रहा ब्रह्म राक्षसाः। न रोगा वातिकापैताः श्लेष्म संभविनस्तथा। नाकालमरणं तस्य कदापि च भविष्यति। शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः। किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः। देवा भवेत्सु यद्दुःखं कथ्यतां तत्संशयम्। नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च। एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं। विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः। देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वजा। दैत्यारे कामजनक सर्वकामफलप्रदा। महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण। मत्स्यावतार वेदानाम् उद्धाराधाररूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जयाकूपार दैत्यारे शूरकार्यसमर्पका। अमृताप्तिकरेशान कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिशूकररूपधृक्। मह्युद्धार कृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वैर्धृक्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितम्। बलिं संच्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे। रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे। श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः। भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये। बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते। कल्किरूपं समादध्यौ देवदेवाय ते नमः।
दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीठवाससं प्रणिमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसाः न रोगावातिका पैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्तिः न दूरतः देवा भवेत्सु यद्दुःखं कथ्यतां तद् संशयम् नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वजा दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतार वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वैर्धृक्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय
त्रैलोक्यैश्वर्यमोहितम् बलिं संच्छलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्तिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणिमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः नोपसर्गा न बेताला न ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्तिः न दूरतः देवा भवेत्सु यद्दुःखं कथ्यतां तद् संशयम् नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं
स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वजा। दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका। महाविष्णु ध्रुवेशाद्य जगत् उत्पत्ति कारण मत्स्यावतार वेदानाम् उद्धाराधार रूपका। सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः। जयाकूपार दैत्यारे शूरकार्य समर्पका। अमृताप्तिकरेशान कूर्मरूपाय ते नमः। जयादिदैत्यनाशार्थम् आदिसूकररूपधृक् मह्युद्धार कृतोद्योगा कोलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वैर्धृक्ताङ्गं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितम् बलिं संच्छलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटेयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु। रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणिमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः। उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणध्वं च वरं मत्तु देवाः परमदुर्लभम्। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पृहेत् कदा। अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः।
नोपसर्गान् बेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकापैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवेत्सु यद्दुःखं कथ्यतां तत्संशयम् नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वजा दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगदुत्पत्तिकारण मत्स्यावतार वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीशा मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे शूरकार्यसमर्पका अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थम् आदिशूकररूपधृक् मह्युद्धारकृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वैर्धृक्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितम् बलिं संच्छलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दासरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छलैः भाराक्रान्तां महीं योषा वुञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्
जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणिमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चधा भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणध्वं च वरं मत्तु देवाः परमदुर्लभम् ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कलय उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्मरेत् कदा अलक्ष्मीः कालकर्णे च नाक्रामेतत् गृहं सुराः नोपसर्गान् बेताला न ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैताः श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति शान्तिश्चिरकालस्था भोगाः सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गेहे यः स्तोत्रपाठकः किं पुनर्बहुलोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्तिमुक्ति न दूरतः देवा भवेत्सु यद्दुःखं कथ्यतां तत्संशयम् नाशिष्यामि न सन्देहश्चात्रिकार्योऽर्णेव च एवं श्रीमद्भगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्विशाकपिम्।